सर्वेभ्यः नमो नमः। अहं श्रीविद्या। अद्य गणितदिनं पुनस्कृत्य गणितविषयम् अधिकृत्य किञ्चित् वक्तुकामोऽस्मि। गणितम् एकं विज्ञानं यः सर्वासु विद्यासु आधाररूपेण प्रतिष्ठितम्। प्रतिदिनम् अस्माकं जीवनस्य प्रत्येकं क्षणं गणितेन सम्बन्धितं भवति। वित्तीयं व्यवस्थापनं, वास्तुकला, यानविज्ञानं तथा तन्त्रज्ञानम् इत्यादिक्षेत्रेषु गणितस्य महत्त्वम् अपरिहार्यं वर्तते। अद्य अस्माभिः एकस्य महानः गणितज्ञः श्रीनिवासरामानुजस्य जीवनप्रयाणं च स्मर्यते। सः तमिळ्नाडुराज्ये एकस्मिन् साधारणे गृहे जन्म प्राप्य केवलम् आत्मनः प्रतिभया गणिते अद्भुतं योगदानम् अयच्छत्। बाल्यकालतः एव सः गणिते अपूर्वं कौशल्यं दर्शयति स्म। तेन गणितस्य अनेकाः सूत्राणि आविष्कृतानि, यैः आधुनिकगणितस्य प्रगतिः अपूर्वं वर्तते। रामानुजस्य कार्याणि विशेषतः अपरिमेयसङ्ख्यानां तथा चक्रवालस्य सिद्धान्तः इत्यादिषु प्रमुखं स्थानं प्राप्नुवन्ति। तस्य जीवनम् अस्मान् शिक्षयति यथा कठिनं परिश्रमं, श्रद्धा च मनुष्यं सफलं करोति। तस्य गुणाः अद्यापि नवयुवकानां प्रेरणायाः स्रोतं भवन्ति। अस्माभिः अपि गणितस्य अध्ययनं न केवलं परीक्षायाः कृते, किन्तु जीवनस्य सर्वेषु क्षेत्रेषु गणितं यथार्हम् उपयोगं कर्तुं च प्रयत्नः करणीयः। अतः गणितदिवसस्य महत्त्वं ज्ञात्वा अध्ययनं तथा नवमविचाराणां सृजनं कर्तुं सङ्कल्पं करोतु। अन्ते भवत्यः भवतीनां च गणितदिवसस्य शुभाशयाः। धन्यवादः।